ओम सुर भारते नमः वंदे मातरम्। वयम् स्मः, वयम् भारतीयाः स्मः, वयम् छात्राः स्मः, वयम् कृषकाः स्मः। ते सन्ति, ताः सन्ति, तानि सन्ति, ते वृद्धाः सन्ति, ते सैनिकाः सन्ति, ते कृषकाः सन्ति, ताः युवत्यः सन्ति, ताः नृत्यांगनाः सन्ति, ताः धेनवः सन्ति, तानि मन्दिराणि सन्ति, तानि पुस्तकानि सन्ति। एवमेव सरलवाक्यानाम् अभ्यासं कुर्वन्तु। जयतु संस्कृतं, जयतु भारतम्।